श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। ॐ नमो भगवते वासुदेवाय। श्रीमद्भागवतमहापुराणे प्रथमस्कन्धः अथ पञ्चमोऽध्यायः। सूत उवाच अथ तं सुखमासीनः उपासीनं बृहच्छ्रवाः देवर्षिः प्राह विप्रर्षिं वीणापाणिः स्मयन्निव। सूत उवाच अथ तं सुखमासीनः उपासीनं बृहच्छ्रवाः देवर्षिः प्राह विप्रर्षिं वीणापाणिः स्मयन्निव। नारद उवाच पाराशर्य महाभाग भवतः कच्चिदात्मना परितुष्यति शारीरः आत्मा मानस एव वा। जिज्ञासितं सुसम्पन्नम् अपि ते महदद्भुतं कृतवान् भारतं यस्त्वं सर्वार्थपरिबृंहितं। जिज्ञासितम् अधीतं च यत्तद्ब्रह्म सनातनम् अथापि शोचस्यात्मानम् अकृतार्थ इव प्रभो। व्यास उवाच अस्त्येव मे सर्वमिदं त्वयोक्तं तथापि नात्मा परितुष्यते मे। तन्मूलम् अव्यक्तम् अगाधबोधं पृच्छामहे त्वात्मभवात्मभूतं। स वै भवान् वेद समस्तगुह्यम् उपासितो यत्पुरुषः पुराणः परावरेशो मनसैव विश्वं सृजत्यवत्यत्ति गुणैरसङ्गः। त्वं पर्यडन् अर्क इव त्रिलोकीम् अन्तश्चरो वायुरिवात्मसाक्षी परावरे ब्रह्मणि धर्मतो व्रतैः स्नातस्य मे नूनमलं विचक्ष्व। श्रीनारद उवाच भवतानुदितप्रायं यशो भगवतो मलं येनैवासौ न तुष्येत मन्ये तद्दर्शनमखिलं। यथा धर्मादयश्चार्थाः मुनिवर्यानुकीर्तिताः न तथा वासुदेवस्य महिमा ह्यनुवर्णितः। न यद्वचश्चित्रपदं हरेर्यशः जगत्पवित्रं प्रगृणीत कर्हिचित् तद्वायसं तीर्थमुशन्ति मानसाः न यत्र हंसा निरमन्त्युशिक्षयाः। तद्वाग्विसर्गो जनदाघविप्लवः यस्मिन् प्रतिश्लोकम् अबद्धवत्यपि नामानि आनन्दस्य यशोङ्गितानि यत् शृण्वन्ति गायन्ति गृह्णन्ति साधवः। नैष्कर्म्यमप्यच्युतभाववर्जितं न शोभदे ज्ञानमलं निरञ्जनं। कुतः पुनः शश्वदभद्रमीश्वरे न चार्पितं कर्म यदप्यकारणम्। अथो महाभाग भवान् अमोघदृक् शुचिस्रवाः सत्यरतो धृतव्रतः उरुक्रमस्याखिलबन्धमुक्तये समाधिनानुस्मर तद्विचेष्टितं। ततोऽन्यथा किञ्चन यद्विवक्षतः पृथग्दृशस्तत्कृतरूपनामभिः न कुत्रचित् क्वापि च दुःस्थिता मतिः लभेत वाताहतनौरिवास्पदम्। जुगुप्सितं धर्मकृतेऽनुशासतः स्वभावरक्तस्य महान् व्यतिक्रमः यद्वाक्यतो धर्म इतीतरस्थितः न मन्यते तस्य निवारणं जनः। विचक्षणोऽस्यार्हति वेदितुं विभोः अनन्दपारस्य निवृत्तितः सुखं प्रवर्तमानस्य गुणैरनात्मनः। ततो भवान् दर्शय चेष्टितं विभोः। त्यक्त्वा स्वधर्मं चरणाम्बुजं हरेः भजन् अपक्वोऽथ पतेत्ततो यदि यत्र क्व वा भद्रमभूदमुष्य किं को वार्थ आप्तोऽभजतां स्वधर्मतः। तस्यैव हेतोः प्रयतेत कोविदः न लभ्यते यद्भ्रमताम् उपर्यथः। तल्लभ्यते दुःखवदन्यतः सुखं कालेन सर्वत्र गभीररंहसा। न वै जनो जादुकथञ्जनाव्रजेत मुकुन्दसेव्यन्यवदङ्गसंसृतिं स्मरन् मुकुन्दाङ्घ्र्युपगूहनं पुनः विहातुमिच्छेन्नरसग्रहो यतः। इदं हि विश्वं भगवानिवेतरः यतो जगत्स्थाननिरोधसम्भवाः
तद्धि स्वयं वेद भवांस्तथापि वै प्रादेशमात्रं भवतः प्रदर्शितं त्वमात्मनात्मानमवेहि अमोघदृक् परस्य पुंसः परमात्मनः कलाम् अजं प्रजातं जगतः शिवाय तन्महानुभावाभ्युदयोऽधिगण्यताम् इदं हि पुंसस्तपसः श्रुतस्य वा स्विष्टस्य सूक्तस्य च बुद्धिदत्तयोः अविच्युतोऽर्थः कविभिर्निरूपितः यदुत्तमश्लोकगुणानुवर्णनम् अहं पुरातीतभवेऽभवं मुने दास्यास्तु कस्याश्चन वेदवादिनां निरूपितो बालक एव योगिनां शुश्रूषणे प्रावृषि निर्विविक्षताम् ते मय्यपेदाखिलचापलेर्भके दान्ते धृतक्रीडनकेऽनुवर्तिनि चक्रुः कृपां यद्यपि तुल्यदर्शनाः शुश्रूषमाणे मुनयोऽल्पभाषिणी उच्छिष्टलेपान् अनुमोदितो द्विजैः सकृत्स्म भुञ्जे तदपास्तकिल्बिषः एवं प्रवृत्तस्य विशुद्धचेतसः तद्धर्म एवात्मरुचिः प्रजायते तत्रान्वहं कृष्णकथाः प्रगायताम् अनुग्रहेणाशृणवं मनोहराः ताः श्रद्धया मेनुपदं विशृण्वतः प्रियस्रवस्यङ्गममाभवत् रुचिः तस्मिंस्तदा लब्धरुचेर्महामुने प्रियस्रवस्य स्खलिता मतिर्मम ययाहमेतत् सदसत् स्वमायया पश्ये मयि ब्रह्मणि कल्पितं परे इत्थं शरत् प्रावृषिकावृतू हरेः विशृण्वतो मेऽनुसवं यशोमलं सङ्कीर्त्यमानं मुनिभिर्महात्मभिः भक्तिप्रवृत्तात्मरजस्तमोपः तस्यैवं मेनुरक्तस्य प्रसृतस्य हतैनसः श्रद्दधानस्य बालस्य दान्तस्यानुचरस्य च ज्ञानं गुह्यतमं यत्तत् साक्षात् भगवतोदितम् अन्ववोचन् गमिष्यन्तः कृपया दीनवत्सलाः येनैवाहं भगवतः वासुदेवस्य वेधसः मायानुभावम् अविदं येन गच्छन्ति तत्पदम् एतत् संसूचितं ब्रह्मन् तापत्रयचिकित्सितं यदीश्वरे भगवति कर्म ब्रह्मणि भावितम् आमयो यश्च भूतानां जायते येन सुव्रत तदेव ह्यामयं द्रव्यं न पुनाति चिकित्सितम् एवं नृणां क्रियायोगाः सर्वे संसृतिहेतवः त एवात्मविनाशाय कल्पन्ते कल्पिताः परे यदत्र क्रियते कर्म भगवत्परितोषणं ज्ञानं यत्तदधीनं हि भक्तियोगसमन्वितं कुर्वाणा यत्र कर्माणि भगवत्शिक्षया सकृत् गृह्णन्ति गुणनामानि कृष्णस्यानुस्मरन्ति च नमो भगवते तुभ्यं वासुदेवाय धीमहि प्रद्युम्नायानिरुद्धाय नमः संकर्षणाय च इति मूर्त्यभिधानेन मन्द्रमूर्तिम् अमूर्तिकं यजदे यज्ञपुरुषं स सम्यक् दर्शनः पुमान् इमं स्वनिगमं ब्रह्मन् अवेत्यमदनुष्ठितम् अदान्मे ज्ञानमैश्वर्यं स्वस्मिन् भावं च केशवः त्वमप्यदभ्रश्रुतविश्रुतं विभोः समाप्यते येन विदाम्बुभुत्सितम् आख्याहि दुःखैर्मुहुरर्दितात्मनां संक्लेशनिर्वाणमुशन्ति नान्यथा त्वमप्यदभ्रश्रुतविश्रुतं विभोः समाप्यते येन विदाम्बुभुत्सितम् आख्याहि दुःखैर्मुहुरर्दितात्मनां संक्लेशनिर्वाणमुशन्ति नान्यथा इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे व्यासनारदसंवादे पञ्चमोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः।
गोपिका जीवनस्मरणं गोविन्द गोविन्द।